अथ गणेशभुजङ्गस्तोत्रम् रणक्षुद्रघण्टानिनादाभिरामम् चलत्ताण्डवोद्दण्डवत् पद्मतालम् लसत्तुन्दिलाङ्गोपरि व्यालहारम् गणाधीशमीशानसूनुं तमीडे ध्वनिध्वंसवीणाल्लयोल्लासिवक्त्रम् स्फुरच्छुण्डदण्डोल्लसद्बीजपूरम् गलद्दर्पसौगन्ध्यलोलालिमालम् गणाधीशमीशानसूनुं तमीडे प्रकाशज्जपारक्तरत्नप्रसूनप्रवालप्रभातारुणज्योतिरेकम् प्रलम्बोदरं वक्रतुण्डैकदन्तम् गणाधीशमीशानसूनुं तमीडे विचित्रस्फुरद्रत्नमालाकिरीटम् किरीटोल्लसच्चन्द्ररेखाविभूषम् विभूषैकभूषम् भवध्वंसहेतुम् गणाधीशमीशानसूनुं तमीडे उदञ्चद्भुजावल्लरी दृश्यमूलोच्चलद्भ्रूलता विभ्रमभ्राजदक्षम् मरुत्सुन्दरी चामरैः सेव्यमानम् गणाधीशमीशानसूनुं तमीडे स्फुरन्निष्ठुरालोलपिङ्गाक्षितारम् कृपाकोमलोदारलीलावतारम् कलाबिन्दुगं गीयते योगिवर्यैः गणाधीशमीशानसूनुं तमीडे यमेकाक्षरं निर्मलं निर्विकल्पं गुणातीतमानन्दमाकारशून्यम् परं पारमोङ्कारमाम्नाय गर्भम् वदन्ति प्रगल्भं पुराणं तमीडे चिदानन्दसान्द्राय शान्ताय तुभ्यम् नमो विश्वकर्त्रे च हर्त्रे च तुभ्यम् नमोऽनन्तलीलाय कैवल्यभासे नमो विश्वबीजप्रसीदेशसूनो इमं सुस्तवं प्रातरुत्थाय भक्त्या पठेद्यस्तु मर्त्यो लभेत् सर्वकामान् गणेशप्रसादेन सिद्ध्यन्ति वाचो गणेशे विभौ दुर्लभं किं प्रसन्ने इति श्रीमच्छङ्कराचार्यविरचितं गणेशभुजङ्गस्तोत्रं सम्पूर्णम्।